श्रीगणेशाय नमः गणेश स्तोत्र श्री महालक्ष्मी उवाच नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः देहाय अनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः चराचरमयायैव चराचरविवर्जितयोगशान्तिप्रदात्रेते चरा सदा योगीस्वरूपिणे अनादये गणेशायादिमध्यन्तस्वरूपिणे आदिमध्यन्तहीनाय विघ्नेशाय नमो नमः सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः विनायकाय सर्वेषां नायकाय विशेषतः ढुण्डिराजाय हैरम्ब भक्तिशाय नमो नमः सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मकर्मादिहीनाय लम्बोदरनमस्तु ते योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिगणायैव ब्रह्मभूताय ते नमः किं स्तौमि गणनाथं त्वं सतां ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वं तेन तुष्टो भव प्रभो धन्याहं कृतकृत्याहं सफलो मे भवो भवत् धन्यो मे नाथ यया दुष्टो गजानना एवं स्तुतवती साधं भक्तियुक्ते चेतसा शास्त्रुयुक्ता बभूवात् बाष्पकण्ठायुधिष्ठिरा तामुवाच गणाधीशो वरं यथेप दास्या ते महालक्ष्मी भक्तिभाषिता